दिवाकरं वन्दे शैलसुतां सुतं गणपतिं सिद्धिप्रदं कामदम्। ॐ गणानन्द्वा गणपति गो हवामहे, प्रियानन्द्वा प्रियपति गो हवामहे, निधिरान्त्वा निधिपति गो हवामहे, वशो मम स्वाहा। गणपतये। गणानन्द्वा गणपति गो हवामहे, प्रियानन्द्वा प्रियपति गो हवामहे, निधिनान्त्वा निधिपति गो हवामहे, वशो मम स्वाहा। गणपतये। ॐ गणानन्द्वा गणपति गो हवामहे, प्रियानन्द्वा प्रियपति गो हवामहे, निधिनान्त्वा निधिपति गो हवामहे, वशो मम स्वाहा। गणपतये। ॐ एकदन्ताय विद्महे, वक्रतुण्डाय धीमहि, तन्नो दन्ते प्रचोदयात् स्वाहा। गणपतये। ॐ गणपतये नमः स्वाहा। गणपतये। ॐ पुरुषसुगतमन्त्रस्य साध्यनारायण ऋषेः पञ्चदशार्चानुष्टुपछन्दाः षोडशार्चादृष्टुपछन्दे वा पुरुषो बीजं जगत्सगति नारायणो देवता यजमान सङ्कल्पिता विट्टसिद्धौ पुरुषसुगतेन साकल्यसमिताच्यादिभिहोत्रवेशाः होमे विनियोगाः। सवितृमण्डलमाध्यवर्ती नारायण सरसिजा सरसर्निविष्ट केयूरवन्मकरकुण्डलवान् किरीटी हारी हिरण्मय वपुर्धृतशङ्खचक्र। ॐ सहस्रशीर्षा पुरुषः सहस्राख्य सहस्रपाद सभूमिको सर्वदा श्रुत्वात्यतिष्ठ दशाङ्गुलं स्वाहा। इदं नारायणाय। वेदको सर्वं तद्भूतं च भाव्यं मा उतामृतत्वस्येषा नो जदन्नेनातिरोहति स्वाहा। इदं नारायणाय। महिमातोऽध्यायामुष्यपूरुषः पादसपिषु वा भूतानि त्रिपादस्यामृतं दिवे स्वाहा। इदं नारायणाय। त्रिपादोर्ध्व उदयित पुरुषः पादोऽस्येह भवत् पुनः ततो विश्वन् विक्रामत्शासनानशने अधि स्वाहा। इदं नारायणाय। ततो विराट जायत विराजो अधिपूरुकः सदातो अतिरिचत पश्चात् भूमिमथो पुनः।